नमस्सभाजे सभापतिभ्यश्च अस्मिन् श्री वेंकटेश्वर वेद विश्वविद्यालयेन प्रचाल्यमाने अस्मिन् विश्व वैदिक विज्ञान सम्मेलने अहम् अज्ञाराधनस्य वैज्ञानिकता सामान्यतया वैदिक विज्ञानेपि प्रधानतया यज्ञयागादि कर्मानुष्ठानमेव प्रतिपादितम्। कर्मस्मार्थं विवाहाग्नौ कुर्वीत प्रत्यहं गुरुहि दारकाल हृदयवापि श्रोतं वैतानिकाग्निषु इत्यादि स्मृतिवाक्य प्रमाणात् अज्ञाराधनमेव प्रधानतया कर्तव्यम्, अनन्तरमेव यज्ञयागादि कर्मानुष्ठानमेव वयं दृश्यते। तथा च सामान्यतया प्रपञ्चेऽस्मिन् विश्वमपि नियतं यत् किञ्चित् रूपं व्यञ्जयितुं न शक्यते। मयापि अज्ञाराधनस्य वैज्ञानिकता इत्यमुं विषयम् अधिकृत्य किञ्चित् वक्तुकामोऽस्मि। तथा च विश्वमपि नियतं यत् किञ्चित् रूपं व्यञ्जयितुं न शक्यते, निरन्तरमपि परिवर्तितं भवति। तथा च प्रकृतौ द्रव्याणि परस्परसंयोगेन विविधरूपाणि प्राप्नुवन्ति। उदाहरणार्थं वयं पश्यामश्चेत् जल मृत् संयोगेन घटादि रूपं, बीज मृत् जल संयोगेन वनस्पति रूपं, तथा च शुक्र शोणित संयोगेन संतानोत्पत्ति इत्यादि एवं रूपेण च जल अग्नि संयोगेन विविधाः आविष्काराः संभाव्यन्ते। प्राचीन कालादारभ्य यज्ञीय संस्कृतिम् अनुसृत्य भारतदेशमपि उत्कृष्टतमं स्थानमपि प्राप्नोति। मानवाः प्रधानतया अज्ञाराधनमेव कुर्वन्ति स्म। इतः पूर्वतनादारभ्य यज्ञस्वरूप परमात्मा आराधनेन पुरुषार्थसिद्धिं प्राप्नुवन्ति मानवाः। इतः पूर्वमेव मया उक्तं, वेदे प्रधानतया यज्ञाराधनमेव दृश्यते। वेदा हि यज्ञार्थम् अभिप्रवृत्ताः इति वेदाङ्गज्योतिष वचनेन ये यज्ञ यागादि कृत्वानुष्ठान तत्पराः सन्ति ते सर्वे इष्टप्राप्तिं परमात्मानं च प्राप्नुवन्ति। सामान्यजनाः अपि तेजोरूप आराधनेन नाम दीपाराधनेन इत्यादि विधानेन च सूर्याराधनेन च वाञ्छित फलानि प्राप्नुवन्ति। वैदिक वाङ्मये एव अग्नेः नानाविध नामानि सन्ति। ये किञ्चित् यथा वह्निः, वैश्वानराः, हविरशनाः, तनूनपात्, नाराशंस, बर्हिः, पष्टा, स्वाहाकृति, यज्ञाः, वनस्पतिः, वैतारण, शेवृधः, दधिक्र, घृतप्रतीक, घृतपृष्ठ, अथर्व, विद्युत, क्रव्याद, वृषभ, द्रवन्न, सर्पिरासुतिः, ज्वलनः, अनलः, देवयाज, ऊर्जा, उतभक्, दहनः, हव्यवाहन, कव्यवाहन, बड़बानन, दावानन, सांतप, व्रतपति, तेज, वृषाकपि, हविर्भुक्, सविता इत्यादि नानाविध नामधेयानि गम्यते। सामान्यतया प्रथमतः सृष्टि आविर्भाव समयेपि देवगणाः सर्वे प्रथमाः अग्निं सृष्ट्वा तस्मात् अज्ञात् हविरूप यज्ञभागं स्वीकृत्य मानवानां कृते पुरुषार्थसिद्धिं दीयते इति तत्र प्रतिपादितम्। एतद्विषयमपि शतपथेपि एवं दृश्यते। तद्वा एतमेतदग्रे देवानामजगत तस्मादग्निः स जातः पूर्वप्रेयाय यो वै पूर्व एत्यग्र एतीति वै तमाहुः सो एवास्याग्निता इति। तथा च ऋग्वेदेपि ये मित्रादि स्वरूपाणि मित्रं हो वे मित्रगो हो वे पूददक्षं वरुणं च ऋषादासं धियं घृताचिग्साधन्त इति वचनात् वेदोक्तवचनात् मित्रस्वरूप अग्नेः तथा च वरुणस्वरूप जलसंयोगद्वारा विशेषवायुः अपि उत्पद्यते। तस्मात् वायोः हाइड्रोजन ऑक्सीजन मिश्रितेन H2O रूपेण च परिणमते। तस्मात् वायुना वृष्टिः संभवति। अमं विषयम् अधिकृत्य तैत्तिरीय आरण्यके वा समानमेतदुदकम् उच्चैत्य वचाभिः
भूमिं पर्जन्याजन्वन्ति दिवं जन्वन् जज्ञय इति वचनात् एवं रूपेण च अवगम्यते। तथा च आज्ञवैशिष्ट्यमपि आश्वराजनगुह्ये अपि एवं भवति। अग्निमुखा वै देवाः पाणिमुखाः पितरः इति तत्र देवताः अग्निरूपो भूत्वा हवनाङ्गद्रव्याणि स्वीकृत्य तृप्तिं प्राप्नुवन्ति। तद्वदेव पितरः अपि पाणिकृत नाम श्राद्ध तर्पणादिरूपेण च तृप्ताः भवन्ति इति च गम्यते। तथा च वेदोक्त यज्ञयागादिकर्मणाम् आचरणकाले यानि यानि विहितद्रव्याणि आहुतिं दीयते तस्मात् आहूत्य विहित सूक्ष्मशक्त्या शब्दतरङ्गाः अपि उत्पद्यन्ते। ते तरङ्गाः सर्वत्र व्याप्य सकलविधफलप्रदानानि दीयते। तथा च सुप्रीताः देवताः अस्माकं कृते अभीष्टफलदानादिकं प्रयच्छन्ति। अयं विषयः श्रुतिवचनात् एवं गम्यते। पूर्णादर विपरापदसुपूर्णा पुनरापात वस्नेव विक्रेणावाह ईशमूर्जग् शतक्रतो। तथा च यास्कमतानुसारेण कुंडे अग्निकुंडे उत्पन्न अग्नि तमसः अपि 250 डिग्री दारभ्य 600 डिग्री पर्यन्तं तमः प्रभवति इति उक्तम्। एतदपि उष्णतमः पर्यावरणे विविधरूपैः परिणमनं कृत्वा विशिष्ट फलदानादिकं प्रयच्छन्ति। शतपथब्राह्मणेऽपि अग्निविशेषाः एवं विप्रियते। प्राणो वैर्नृषन् मनुष्या नरस्तस्योऽयं मनुष्येषु प्राणोऽग्न्यस्तमेतत् प्रीणात्यप्सुषते वीडिति योऽप्स्वग्न्यमेतत् प्रीणाति बर्हिषते वीडिति य ओषधीष्वग्निस्तेमेतत् प्रीणाति वनसते वीडिति यो वनस्पतिष्वग्निस्तमेतत् प्रीणाति स्वर्धिवीडेदित्ययमग्निः स्वर्विदमवे वैदग्निं प्रीणाति इति। एवं शतपथ ब्राह्मणवचनानुसारेण सारं मानव शरीरे स्थित प्राणे नृषत् अग्निरूपेण जले आप्सुषद अग्निरूपेण ओषधीषु बर्हिषत् अग्निरूपेण वनेषु वनसत् इति अग्निरूपेण च व्याप्य तथा च सर्वत्रापि अग्निरूपेण च सर्वेषां रक्षणं कुर्वन्ति। तथा च परिवर्तित समानतया वयं यज्ञकुण्डमपि नाना प्रकाराः यज्ञकुण्डानि नानाविधप्रकाराः सन्ति। परिवर्तित यज्ञकुण्डस्वरूपेणापि नानाविधशक्तयः उत्पद्यन्ते। सामान्यतया वयं जानीमः चतुरस्र त्रिकोण वृत्त योनि अर्धचन्द्र पद्म षट्कोण अष्टकोण इत्यादि कुण्डानि वयं दृश्यते। तथा च चतुरस्रकुण्डद्वारा नाम चतुरस्रकुण्ड अग्निप्रज्वलित विशेषेण च चतुरस्रकुण्डद्वारा सर्वोत्कृष्टत्वफलं वृत्तकुण्डात् प्रजाक्षेमं त्रिकोणकुण्डेन विजयप्राप्तिः पद्मकुण्डेन वैद्यशक्तिः षट्कोणकुण्डेन शत्रुविजयाः अष्टकोणकुण्डेन आरोग्यत्वम् अर्धचन्द्राकारकुण्डेन कुटुम्बसमस्यानां परिष्कारः एवं रूपेण च विविधकुण्डस्वरूपफलानि निर्दिष्टं प्राचीनशास्त्रकारैः। अग्न्याराधनस्य फलमपि किञ्चित् वक्तुकामोऽस्मि। उत्तिष्ठ ब्रह्मणस्पते देवान् यज्ञेन बोधय आयुः प्राणं प्रजां पशून् कीर्तिं यजामानं च वर्धय। तथा च अग्निर्मूर्ध दिवः खगोत्पदः पृथिव्या अयम् अपाग्रेताग्गोऽसि जन्मति। एवं रूपेण च तथा च तनूप अग्ने सतं मे पाहि आयुर्दा अग्ने स्यादुर्मे देहि वर्चोदा अग्ने सवर्चो मे देहि अग्नेयन्मे तन्वा आभूतं तन्मा प्रूण इत्यादि वैदिक वाङ्मये यज्ञानुष्ठानेन आयुष्य प्राण प्रजा पशु कीर्त्यादीनां पुष्टिः वर्धते। तेजो विकासादिकं शारीरिक शुद्धिः मानसिक शुद्धिः निरोगत्वम् इत्यादि नानाविध फलानि अज्ञाराधन फलेन भवति इति वैदिक सनातन धर्म दृष्ट्या ज्ञायते। अतएव प्रधानतया अज्ञाराधनं प्रतिदिनं कर्तव्यमिति वैदिक धर्म शास्त्रोक्तरीत्या वयं जानीमः। एतदवकाशं दत्तवद्भ्यः
श्रीमद्भ्यः कुलसचिवेभ्यः कुलपतिभ्यः सभाध्यक्षेभ्यः विश्वविद्यालय अधिकारिभ्यः धन्यवादान् समर्प्य अहं विरमामि। धन्यवादः।